ताम्रो अरुणः ताम्रो अरुणः ताम्रो अरुणः ताम्रो अरुणः ताम्रो अरुणः ता अवशिष्टौ ता अवशिष्टौ ता अवशिष्टौ ता अवशिष्टौ ता अवशिष्टौ दंपती एव भवतः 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 तयोरेतौ वत्सौ तयोरेतौ वत्सौ तयोरेतौ वत्सौ तयोरेतौ वत्सौ तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च वृत्रश्च वैद्युतश्च वृत्रश्च वैद्युतश्च वृत्रश्च वैद्युतश्च वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः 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 वैद्युत आदित्यस्य वैद्युत आदित्यस्य वैद्युत आदित्यस्य वैद्युत आदित्यस्य वैद्युत आदित्यस्य ता अविशिष्टौ ता अविशिष्टौ ता अविशिष्टौ ता अविशिष्टौ ता अविशिष्टौ दंपती एव भवतः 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 तयोरेतौ वत्सौ तयोरेतौ वत्सौ तयोरेतौ वत्सौ तयोरेतौ वत्सौ तयोरेतौ वत्सौ